భక్తులందరికీ కూడా జరుగుతున్నంతసేపు తదేక దృష్టితో ఒకరితో ఒకరు మాట్లాడుకోకుండా అమ్మవారిని స్వామివారిని చూస్తూ అర్చకుల వారు కైంకర్యం చేసేటువంటి కార్యక్రమాన్ని మనస్సులోనే అనుభూతి చెందుతూ ప్రశాంతముగా చూస్తూ స్తరించండి. మేము సంకల్పం చెప్తాము. ఆ సంకల్పం చెప్పినప్పుడు మీ యొక్క గోత్రనామములు, మీకు కావలసినటువంటి వారి యొక్క గోత్రనామములు కూడా మనస్సులోనే సంకల్పించుకొని మీ యొక్క కోరిన కోరికలు నెరవేర్చుకోవడానికి అమ్మవారిని ప్రార్థించండి. హరి ఓం శుక్లాంబరధరం విష్ణుం జయవర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయే సర్వవిఘ్నోపశాంతయే యశద్వరదవక్తాక్షపారిసజ్జాపరిష్ఠితం విఘ్నం నిఘ్నం చ తదతం విశ్వక్షేణం సమాక్షయే. గోవింద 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 అద్య శ్రీ భగవతో మహాపురుషస్య ఆద్య బ్రహ్మణా విజయప్రాప్తే శ్వేతవరాహ కల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబోద్వీపే భక్తవర్షే భక్తఖండే మేరోః అశ్విన్నవర్తమానే వ్యవహారకే చాంద్రమానేన ప్రభవాది సత్య సంవత్సరాణాం మధ్యే శ్రీ క్రోధీనామ సంవత్సరే దక్షిణాయనే గ్రీష్మ ఋతు ఆషాఢమాసే శుక్లపక్షే ఏకాదశ్యాయాం వాసరః వాసరస్తు సౌమ్యవాసరస్తాయాం శుభనక్షత్ర అనురాధా నక్షత్రయుక్తాయాం శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ శ్రీ భగవతాజ్ఞాయ భగవత్కైంకర్య రూపం శ్రీమన్నారాయణ ప్రీత్యర్థం శ్రీ భోగశ్రీనివాసమేత శ్రీ పద్మావతీ దివ్యశ్రీ చరణారవిందయోః రాజరాష్ట్ర అభివృద్ధ్యర్థం లోకక్షేమాభివృద్ధ్యర్థం సర్వేషాం మహాజనానాం క్షేమశ్రీరవీర్యవిజాయిరారోగ్య అష్ట ఐశ్వర్యాభివృద్ధ్యర్థం ధర్మార్థకామమోక్షచతుర్బిలబలపురుషార్థసిద్ధ్యర్థం ఇష్టకామ్యార్థసిద్ధ్యర్థం మనోవాంఛదాబలపున్నబలసిద్ధ్యర్థం రాజద్వారీ సర్వకార్యానుకూలసిద్ధ్యర్థం శ్రీపద్మావతీ పరిపూర్ణకటాక్షసిద్ధ్యర్థం శ్రీపద్మావతీ దివ్యశ్రీచరణారవిందయోః ప్రాతఃకాల కళ్యాణోత్సవాంగా ఆచార్యముఖేన కారయిష్యే.
वर्षिणः यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यते अग्ने कृत्वा क्रतो गुम्रणो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे भाभ्याम् देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनेमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वेस्तनवो वीतपृष्ठाः तया मदन्तसुतमाद्येषु वयज्ञस्यामपदयोरयेणाम् वैश्वानरो रश्मिभिर्मा पुनादो पादप्राणेन शिरोवयोः या वा पृथिवी पयसा पयोभिः ऋताग्ने यज्ञये पुनीताम् बृहद्भिः सवितस्त्रभिः परिशिष्टैर्देवमन्मभिः अग्नदक्षैः पुनाहि मा येन देवा अपुनता येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनेमहे यः पावमानेरध्येते ऋषिभिः सम्भृतगं रसं सर्वगं सपूतमश्नाति स्वदितं मातरिश्वना पावमानेर्यो अध्येते ऋषिभिः सम्भृतगं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधोदकं पावमाने स्वस्तयनेः सुदुगाहि पयस्वतेः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतकं हितं पावमानेर्दिशन्तु नः इमं लोकमतो अमुं नामान् समर्धयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्तयनेः सुदुगाहि घृतश्रुतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्य पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं पोतं ब्रह्म पुनेमहे इन्द्रसुनीते सहमापुनादो सोमस्वस्त्या वरुण समेच्य यमो राजा प्रवृणाभिः पुनादो मा जातवेदा मोर्जयन्त्या पुनादो भूर्भुवः सुवः संयोरावृणेमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वजगातु भेषजम् षण्णास्तद्विपदे षण्चतुष्पदे ॐ शान्तिः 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 अग्निर्मोर्धादिवद्गतपदः पृथिव्या अयम् अपाग्निर्दाग्निस्य जन्मदे अयमग्न्यः सहस्रेण वाजस्य शतिनस्पतेः मोर्धा कवेरायेण त्वामग्ने पुष्कारादभ्यथार्वानिरमन्थता मोर्ध्ना विश्वस्य वागताः भवो यज्ञस्य रजसश्च नेता यत्राणि यद्भ्यः सचसे शिवभिः दिविमोर्धानं ददिशे स्वर्षान् त्यक्त्वामग्ने चकृषे हव्यवाहम् अबोध्यग्ने समेधा जनानां प्रदेदेन मे वायते मुषासम् यह्वाये वप्रभयामुज्जिहाना प्रभानवस्य स्रतेन गमच्छ अवोजामकवये मेध्यायवच अन्दारो वृष्भाय वृष्णे गवेष्ठिरो नमसास्त्वामामग्नो दिवे वरुक्मम भुव्यञ्चामश्रेत् अयमिह प्राथमोधाय धातृभरोधाय ज्येष्ठोद्धरेष्वेड्याः यमप्नावानो भृगावो विरुचुर्वणेषु चित्रं विभ्वं विषेवेशे जनस्य गोपा जनेष्ठजाग्रे विरग्नसुदक्षस्वविताय नव्यासे घृतप्रादेको बृहदादे विस्पृशाद्भिमद्युभात् भरतेभ्यः शुचेः त्वामग्ने अङ्गेरसो गुहाहितमण्डविन्दन् शुश्रियाणं वने वने सजायसे मध्यमानः सह महत्त्वामाह सहसस्पुत्रमङ्गिरः सखाय सम्वत्सम्यञ्चमिषग्नस्त्वमञ्चाग्नये
परिशिष्टायक्षते नामोर्जोनत्रयसहस्वते सज्ञ समेत्य वसवृषन्नग्न विश्वान्यर्य इलस्पदे समेध्यसे सनो वसोऽन्याभरा त्वामग्ने हविष्मं त्वादेवं मर्ता स एलते मन्ये त्वा जातवेदसज्ञसहव्यावक्ष्यानुषक् त्वाञ्चत्रश्रवस्तमहवं देविक्ष्वजन्तवाः शोचिष्के शम्बरप्रियोऽग्ने हव्यायवोह्लवे हेनावो अग्निर्नमसोर्जोनपादमाहुवे प्रियञ्च तिष्ठमरदिग्स्वध्वरं विश्वस्य दूतममृतम् विश्वस्य दूतममृतं विश्वस्य दूतममृतम् स योजते अर्षा विश्वभोजसा सदोद्रवत्स्वाहुतः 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 सुब्रह्मा यज्ञशुषमे वशोनां देवग्नराधो जनानाम् अग्नवाजस्य गोमात ईशानः सहसो यः अस्मद्देह जातवेदो महेश्रवः स ये धानो वसुष्कविरग्निरेलेन्यो गिराम् एवदस्मभ्यं पूर्वणे गदेदेः क्षपोराजन्नुतत्मनाग्नवस्तो ऋतोषसाः सदिग्मजम्भरक्षसोदः प्रते भद्रो नो अग्निराहोतो भद्राराते स्वभगभद्रो अध्वरः भद्रा उत प्रशस्तयः भद्रा उत प्रशस्तयो भद्रं मणक्रनुष्ववृत्रतोर्ये एनासमत्सो सासः एनासमत्सो सासः वस्थिरातनु हि भोरिशर्धताम् अनेमात अभीष्टभिः अग्नन्तं मन्ये यो वसुरस्तय्यन्ते धेनवः अस्तमर्वन्त आशवस्तन्नित्यासो वाजिनैषज्ञ स्तोतृभ्य आभरा सो अग्निर्यो वसुग्रणे संयमायन्ते धेनवः समर्वन्तो रघुद्रुवसज्ञसो जाता ससोरय इषज्ञस्तोतृभ्य आभरा उभयश्चन्द्रसर्पेषो दर्भे श्रेरेष आसने उतो नवत्पो पूर्व्या उग्धेषु शवसस्पतैषज्ञ स्तोतृभ्य आभरा अग्नेतमद्या स्वन्नस्त्वमे क्रतुन्न भद्रज्ञ हृदय स्पृशम् ध्यामातवोहेः अधाह्यग्ने कृतो भद्रस्य दक्षस्य साधोः रथे रथस्य बृहतो बभूथ भर्णो अर्कैर्भवानो अर्वां स्वर्णज्योतेः अग्ने विश्वेभ्यः सुमना अनेकैः अग्नज्ञहोतारं मन्येदास्वं तम्बशोज्ञ सोनज्ञ सहसो जातवेदसं व्यपन्न जातवेदसम् ऊर्ध्वया स्वध्वरो देवो देवाच्याकृपाम् घृतस्य विभ्राष्टे मनोवष्टे शोचषा जुक्पानस्य सर्पिषाः अग्ने त्वन्नो अन्ताम उत त्राता शिवो भावावरुध्या वसोरग्निर्वसोश्रवा अच्छानक्षेद्युमत्तामग्रयन्दाः तं त्वाशोचेष्ठदे दिवस्वम्नाय नो न मे महे सखिभ्यः येन ऋषायस्तपसा सत्रमाय निन्दाना अग्नज्ञस्वाराभरन्दः तस्मिन्नहं दधेनाघे अग्नेयमाहुर्मनवस्तेर्नभार्यषम् तं पत्नीभिरणो गच्छेम देवाः पुत्रैर्भ्रातृभिरुत वा हिरण्यैः नागं गृभ्राणा सुकृतस्य लोके तृतीये पृष्ठे अधिरोचने दिवः वाचो मध्यमरुहद्भुरन्युरयमग्ने सत्पादिश्चेकेतानः पृष्ठे पृथिव्यानिः दोदवेद्यो ददधस्पद कृणुताञ्य प्रतन्यवः अयमग्निर्वेरतमो वयोधा सहस्रयो योदतामप्रयुज्झन् भ्राजम
शरीरस्य मध्य उपप्रयाय दिव्यानि दामां सम्प्रत्यावद्धमुपसम्प्रयाताग्ने पथो देवयानान् कृणोध्वम् पुनः कृण्वाना पितराय वानान् वाताग्नसे त्वयदन्तो मेतम् उद्बध्य स्वाग्ने प्रते जागृहे त्वमिष्टापूर्ते सज्ञासृजधामयञ्च अस्मिन् सधस्थे अध्युत्तरस्मिन् विश्वे देवा यजमानश्च सेदता येन वहसि सहस्रं येनाग्ना सर्ववेदसम् येनेमै यज्ञन्नो नय स्वर्देवेषु गन्तवे प्रस्तरेण परिधिना सृजा वेद्या च बर्हिषा निचमै यज्ञन्नो नय स्वर्देवेषु गन्तवे अयन्ते योनिः ऋत्वयो यतो जातो अरोजथाः तञ्जानन्नग्न आरोहाधाः न वर्धयारयम् तपश्च तपस्यश्च शैशिरार्तो अग्नेरन्दश्लेषोऽसि कल्पेदान्या वा पृथिवे कल्पं दामापौषधय कल्पं दामग्नयः पृथङ् मम ज्येष्ठ्याय सौराताः ये अग्नयः समानसोऽन्तराद्या वा पृथिवे इमे शैशिरार्तो अभिकल्पमाना इन्द्रामिव देवा अभिसंवे संदतया देवतायोऽङ्गिरस्व ध्रुवे सेदतम् परमेष्ठे त्वा साधयतु दिवस्पृष्ठे ज्योतिष्मते विश्वस्मै प्राणाय पानाय यानाय विश्वं ज्योतिर्यच्छा सूर्यस्तेऽधिपतिस्तया देवतायाङ्गिरस्वध्रुवासेदा लोकं प्रणच्छिद्रं प्रणाथो सेदध्रुवात्वम् राज्ञे त्वा बृहस्पतिरस्मिन् योना अशेषदन् ता अस्य सोददोहसस्वमग्रश्रेणन्द पृष्णयः जन्मं देवानां विसस्त्रष्वारो जने दिवः इन्द्रं विश्वा वेवर्धन् समुद्रव्या च संगिरः रथेदामग्ररथेनां वाजानाज्ञासत्पादिं पतिम् क्रोधदश्वो नयवस विष्यन्यदामः संवराणाद्यस्तात् पादस्य वातो अणोवाते सोचरधस्मते व्रजानं कृष्णमस्ते आयोष्वासदने साधयाम्यवतच्छायायाज्ञ समुद्रस्य हृदये रश्मेवतेऽम्भास्वादे मायान्याम्भास्य पृथिवी पूर्वन्तरिक्षम् परमेष्ठे त्वा साधयतु दिवस्पृष्ठे व्यचस्वते प्रथस्वते दिवं यच्छ दिवं रग्नाः दिवं माहिज्ञसेः विश्वस्मै प्राणाय पानाय व्यानाय दानाय प्रतिष्ठाय चरित्राय सूर्यस्त्वाभिपातुमह्या स्वस्त्या छर्दिषा सन्तामेन तया देवताङ्गिरस्वध्रुवासेदा लोकध्रुवे सेदतम् लोकं प्रणता अस्येन्द्रं विश्वाः नमस्ते रुद्रमण्यव उतो दैषवे नमः बाहुभ्याः मुदते नमः याते रुद्रशिवा धनोरघोरापापकाशिने तया नस्तन्वा सन्दामया गिरे सन्दाभिजाकसे यामिषङ्गिरिसन्दाहस्ते बिभर्ष्यस्तावे शिवाङ्गेरित्रताङ्कोरुमाहिज्ञासे परोषं जगत् शिवेन वचा सा त्वागिरिशाच्चाह वदामसि यथा न सर्वमिज्जगत् यक्ष्मज्ञसुमना असत् अध्यावोचादधिवक्ता प्रथमो देव्योऽभिषके अहेज्ञश्च सर्वान् जम्भयन् सर्वास्तयातु धान्योधरा च परासुवा असौ व्यस्ताम्रो अरुणवत बभ्रस्व मङ्गलाः एचैनज्ञा रुद्रा अभितो दिक्षश्रुता सहस्रशोभेषा द्वेहेलयेमहे असव्यो वसर्पादिनीलग्रीवो विलोदः
गोपादृष्टन्न दृष्टन्दहार्यस दृष्टो मृळयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेलुषे अथो य अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्च धन्वानस्त्वमुभयोरार्त्न्योर्जाम् याश्च ते हस्तकिषवः पराता भागवो वपा धनो कवर्नो विशल्यो बाणावां उत अनेसन्नस्य यायिषवः भुरस्य निषङ्गतिः परे ते धन्वानो हेतिरश्मान् रणक्तु विश्वताः अथो य एषोऽध्यस्तवारे अस्मन्निधेहितं याते हेतिर्मे लोष्टमहस्ते बभूव ते धनोः तयास्मान् विश्वतस्त्वना यक्ष्मया परे भुजा वदत्यधनुष्टज्ञसहस्राक्षसते शुधे निशेर्याशल्यानां मुखाश्वो न सुमना भवा नमस्तायोधायानादुदाय धृष्णवे भाभ्यामुदते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भगं मान उक्षन्तमुतमान उक्षितं मानो वधे पितरं मोदमातरं मानप्रिया तन्वो रुद्ररेरिषः मानस्तोकेतनाय मान आयोषि मानो गोषुमानो अश्वे सुरेरिषः मानो वीरान् रुद्रभामिनो वधेर्हविष्मन्तः सदमित्वा हवामहे नमो हिरण्यमाघवे सेनान्यदिशां जपताय नमो नमो वृक्षेभ्यो हरे केशेभ्यः पशूनां पताय नमः नमस्पिञ्जाराय त्वषे मते पथीनां पताय नमो नमो हरे केशायोपवीतिने पुष्टानां पताय नमः नमो बभ्रोषाय व्याधिनां पताय नमो नमो भवस्य हेत्ये जगतां पताय नमः नमो रुद्राय तदायिने क्षेत्राणां पताय नमो नमः सूतायाहं देवनानां पताय नमः नमो रोहिताय स्थपताय वृक्षाणां पताय नमो नमो भुवन्तय वारिवस्कृताय औषधीनां पताय नमः नमो मन्त्रिणे वाणिजाय कक्षाणां पताय नमो नमः उच्चैर्घोषाय कृन्दय देवत्येनां पताय नमः नमः कृष्णाय दाय धावते सत्त्वानां पताय नमो नमः सह मानायिनीं व्याधिनेनां पताय नमः नमः ककुभाय निषङ्गिनस्तेनानां पताय नमो नमो निचरवे परिचरायारण्यानां पताय नमः नमो वञ्चते परिवञ्चते स्तायोनां पताय नमो नमो निषङ्गिन विशुद्धिमते तस्काराणां पताय नमः नमः सृगायिभ्यो जिघाग्यासद्भ्यो मुष्णतां पताय नमो नमः सिमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पताय नमः नमः उष्णेषिणे गिरिचराय कुलुञ्चानां पताय नमो नमः युषमद्भ्यो धन्वायिभ्यश्च वो नमः नमः धन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो स्यद्भ्यश्च वो नमः नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपभ्यो जाग्रद्भ्यश्च वो नमः नमः शयानेभ्यः आशेनेभ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमः नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः श्वेभ्यो श्वापतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः नमो गणाभ्यस्त्रिघ्नहतेभ्यश्च वो नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमः नमो कृत्सेभ्यो कृत्सापतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमः नमः क्षत्रेभ्यः संग्रहेतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः
नमो निषादेभ्यः पुञ्जिकेभ्यश्च वो नमो नमश्वनेभ्यो मृगयुभ्यश्च वो नमः नमश्वभ्यश्वपादिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः कपर्दिने च व्यप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च सुप्रविष्टाय च नमो मेघृष्टामाय च गोमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षेयसे च नमो वृद्धाय च सवृद्धे च नमो गिर्याय च प्रथमाय च नमो आशवे च जिराय च नमः शीघ्र्याय च शेभ्याय च नमो ऊर्म्याय च वष्मन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च गणेष्ठाय च नमः पूर्वजाय च परजाय च वामाय च बगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः शोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय च वशान्याय च नमः उर्वर्याय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुषेणाय च सुराधाय च नमः शोराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरोधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृशाय च नमो निषङ्गिने च शुद्धिमते च नमस्ते क्षणवे च युधिने च नमः स्वायुधाय च सुदण्डने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नेप्याय च नमः कुल्याय च रस्याय च नमो नादेयाय च वैशन्ताय च नमः कोप्याय च भट्याय च नमः येध्याय च प्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ष्याय च वर्ष्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गवे च पशुपताय च नमः उग्राय च भीमाय च नमो अग्रवधाय च दूरवधाय च नमो हन्द्रजहनेयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः सेध्याय च कोल्याय च नमः सृष्ट्याय च फेन्याय च नमः सिगत्याय च प्रभाक्याय च नमः कृज्ञशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तिने च नमः हिरण्याय च प्रपथ्याय च नमो वृज्याय च गोष्ठ्याय च नमः स्थल्प्याय च गेह्याय च नमो हृद्याय च निवेष्ट्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुष्क्याय च हरित्याय च नमः प्राज्ञसव्याय च रजस्याय च नमो लोप्याय च लप्याय च नमो ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णशदाय च नमः उद्गुरमाहानाय च भिघ्नते च नमः आखिदते च प्रखिदते च नमः ईशुकृतो धनुष्कृद्भ्यश्च वो नमः नमो वह्किरिकेभ्यो देवानाग्हृदायेभ्यो नमो विचिन्वत्केभ्यो नमो वीक्षिणत्केभ्यो नमः अनर्हतेभ्यः द्रापे अन्धसस्पदे दरिद्रनीललोहिता आसां प्रजानाः मेषां पशूनाम् अभेर्मोरोङ्मोचनः किञ्चनामामते इमा रुद्राय तवसे कपर्दिने क्षयद्वेराय प्रभारामहे मतिः यथा समसद्विपदे चतुष्पदे विश्वं मुष्टङ्ग्रामेः अस्मन्नानातुरं याते रुद्रशिवातनो शिवा विश्वाः भेषजे शिवरथस्य भेषजे तया नोम्लजीवसे परेणो हेते रुद्रस्य वृज्यात् परित्वेषस्य दुर्मधर्महि गात् अवस्थिरामघवद्भ्यस्तनुष्वमेभ्यस्तो गायतनायाय मृला मेलोष्टमशिवातमशिवो न सुमना भवा परमे वृक्षायो धन्यदाय कृत्यं सा आचारपिना कम्यभ्रदागाहे
विकेरद्रविलोहित नमस्ते अस्तु भगवः नमस्ते सहस्रज्ञ हेतयोन्यमस्मन्निव बन्धुताः सहस्रान् सहस्रशो बाह्वोस्तव हेतयाः असामिषानो भगवत्पराचेनामुखा कृधि असङ्ख्याता सहस्राणि ये रुद्रादिभूम्यां तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि अस्मिन्माहत्यार्णवेन्द्रक्षे भव अधि तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि नीलग्रेवाशतिकण्ठादिवग्रा उपश्रुताः तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाशतिकण्ठाः सर्वाध्यक्षामाचराः तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि ये वृक्षेषु षष्पिञ्जरा नीलग्रीवाविलोहिताः तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि ये भूतानामधिपतयो विशिखाशक्कपर्दिनाः तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि ये पथां पाध्यरक्षिणा ऐलभृदा आयुर्युधाः तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि ये तीर्थानि प्रचरन्ति शृगाहस्तानि शङ्किनाः तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि येन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान् तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि एतावन्तश्च भूयाज्ञसस्तदिशो रुद्रावेदस्थिरे तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो ये दिवि येषां वर्षमिषावः तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशो देचेर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तु ते यन्विष्मोयश्च नो द्वेष्टितमेषाञ्जम्भे दध्मः नमोऽस्तु रुद्रेभ्यो येऽन्तरिक्षे येषां वातैषावः तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशो देचेर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तु ते यन्विष्मोयश्च नो द्वेष्टितमेषाञ्जम्भे दध्मः नमोऽस्तु रुद्रेभ्यो य पृथिव्यां येषामन्नमिषावः तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशो देचेर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तु ते यन्विष्मोयश्च नो द्वेष्टितमेषाञ्जम्भे दध्मः मृषत् दृशे ददृशे नक्तया चित् अरूक्षितं दृशे एति रूपे अन्नं सह एन अनीकेन सुविदत्र इति सुविदत्रः अस्मे इति यष्टा देवान् आयजिष्ठ इत्यायजिष्ठः स्वस्ति अदब्धः गोपा इति गोपाः उतानः परस्प इति परः पाः अग्ने द्युमदिति द्युमत् उत रेवत् दिदिः स्वस्ति नः दिवः अग्ने पृथिव्याः विश्वायुरिति विश्वा आयुः धेहि यजथा या देवा यत् सीमहि दिवि जातेति दिवि जाता प्रशस्तमिति प्रशस्तं तत् अस्मासु द्रविणं धेहि चित्रं यथा आहोतः मनुषः देवताते देवताता यज्ञेभिः सूनो इति सहसः यजासि एवा नः अद्य समना समानान् उशन् अग्ने उशतः यक्षि देवान् अग्निम् ईडे पुरोहितमिति पुरोहितं यज्ञस्य देवं ऋत्विजं होतारं रत्नधातममिति रत्नधातमम् वृषा सोमाद्युमानिति द्युमान् असि वृषा देव वृषव्रत इति वृषा व्रतः वृषा धर्माणि दधिषे सान्तपना इति सान्तपनाः इदं हविः मरुतः तत् जुजुष्टन युष्माक ऊती ऋषादस इति ऋषा अदसः यः नः मर्तः वसवः दुरुहृणायुरिति दुःहृणायुः तिरः सत्यानि मरुतः जिघागुंसात् द्रुहः पाशं प्रतीति सह मुचीष्ट तपिष्ठेन तपसा हन्तन तं संवत्सरीना इति संवत्सरीना मरुतः स्वर्गा इति सुअर्काः वृक्षया इत्युरुक्षया सगना इति सागणाः मानुषेषु ते अस्मत् पाशान् प्रेति मुञ्चन्तु अगंहसः सान्तपना इति सान्तपनाः मदिराः मादयिष्णवः
पिप्रीहि देवान् उशतः यविष्ठ विद्वान् ऋतून् ऋतुपत इत्युर्तुपते यजा इह ये दैव्याः ऋत्विजः तेभिः अग्ने त्वं होतॄणाम् असि आयजिष्ठ इत्यायजिष्ठः अग्ने यत् अद्याभ्यः अध्वरस्य होतः पावका शोचे एवेः त्वं हि यज्वा ऋता यजासि महिना वीति यत् भूः हव्या वहाय विष्ठाया ते अद्य अग्निना रयिम् अश्न्यवत् पोषम् एवा दिवे दिव इति दिवे दिवे यशसं वीरवत्तममिति वीरवत् तमम् गयस्फान इति गया स्फानः अमीवहेत्यमीवः वसुविदिति वसुवित् पुष्टिवर्धन इति पुष्टिवर्धनः सुमित्र इति सुमित्रः सोमानः भव गृहमेधास इति गृहमेधासः एति गता मरुतः मा अपेति भूतना प्रमुञ्चन्त इति प्रमुञ्चन्तः नः अगंहसः पूर्वीभिः हि ददाशिमा शरद्भिरिति शरद्भिः मरुतः वयं महोभिरिति महःभिः चर्षणीना प्रेति बुद्धिया ईरते एवः महागंसि प्रेति नामानि प्रयज्यव इति प्रायज्यवः तीर्थं सहस्रियं दम्यं भागम् एतं गृहमेधीयमिति गृहमेधीयं मरुतः जुषध्वम् उपेति यम् एति युवतिः सुदक्षमिति सुदक्षम् दोषावस्तोः हविष्मति घृताची उपेति स्वा एनम् अरमतिः वसूयुरिति वसूयुः इमो इति अग्ने वीततमानीति वीततमानि हव्या अजस्रः वक्षि देवतातिमिति देवतातिम् अच्छा प्रतीति नः ई प्रतीति नः ई सुरभीनि वियन्तो क्रीडं वः शर्धः मारुतम् अनर्वाणं रथे शुभमिति रथे शुभम् कण्वा आह अभिप्रेति गायत अत्यासः न ये मरुतः स्वञ्चः यक्षदृश इति यक्षादृशः न शुभयन्त मर्या आह ते हर्म्येष्ठा इति हर्म्ये स्थाः शिशवः न शुभ्राः वत्सासः न प्रक्रीडिन इति प्रक्रीडिनः पयोधा इति पयः धाः प्रेति एषा अज्मेषु विधुरा इव रेजते भूमिः यामेषु यत् युञ्जते शुभे ते क्रीडयः धुनयः भ्राजदृष्टज इति भ्राजदृष्टज इति भ्राजत् दृष्टयः स्वयं महित्वमिति महीत्वं पनयन्त धूतयः उपह्वरेष्वित्युपह्वरेषु यत् अचिध्वं ययिं वयः इव मरुतः केन चित् पथा श्चोतन्ति कोशा आह उपेति वहारथेषु एति घृतम् उक्षता मधुवर्णमिति मधुवर्णम् अर्चते अग्निमग्निमित्यग्निम् अग्निं हवीमभिरिति हवीमाभिः सदा आहवन्त विष्पतिम् हव्यवाहमिति हव्यावाहं पुरुप्रियमिति पुरुप्रियं तं हि शश्वन्तः ईडते सृचा देवं घृतश्च्युतेति घृताश्च्युता अग्निं हव्याय वोढवे इन्द्रा अग्नि इति इन्द्र अग्नि रोचना दिवः श्न्यथत् वृत्रम् इन्द्रं वः विश्वतः परीति इन्द्रं नरः विश्वकर्मन्निति विश्वकर्मन् हविषा वावृधानः विश्वकर्मन्निति विश्वकर्मन् हविषा वर्धनेन रश्मिः असीक्षयाया त्वा अक्षयं जिन्वा प्रेतिरिति इतिः असि धर्माया त्वा अधर्मं जिन्वा अन्वितिरित्यनु इतिः असि दिवे त्वा दिवं जिन्वा सन्धिरिति संधिः असि अन्तरिक्षाया त्वा अन्तरिक्षं जिन्वा प्रतिधिरिति प्रतिधिः असि पृथिव्यै त्वा पृथिवीं जिन्वा विष्टम्भ इति विस्तम्भः असि वृष्ट्यै त्वा वृष्टिं जिन्वा प्रवेति प्रा वा असि अह्ने त्वा अहः जिन्वा
अनुवेत्यनु वा असि रात्रियै त्वा रात्रिं जिन्वा उषिक असि वसुभ्य इति वसुभ्यः त्वा वसून् जिन्वा प्रकेत इति प्राकेतः असि रुद्रेभ्यः त्वा रुद्रान् जिन्वा सुदीतिरिति सुदीतिः असि आदित्येभ्यः त्वा आदित्यान् जिन्वा ओजः असि पितृभ्य इति पितृभ्यः त्वा पितॄन् जिन्वा तन्तुः असि प्रजाभ्य इति प्राजाभ्यः त्वा प्रजा इति प्राजाः जिन्वा पृतनाशाट् असि पशुभ्य इति पशुभ्यः त्वा पशून् जिन्वा रेवत् असि ओषधीभ्य इत्योषधीभ्यः त्वा ओषधीः जिन्वा अभिजिदित्यभिजित् असि युक्तग्रावेति युक्ता ग्रावा इन्द्राय त्वा इन्द्रं जिन्वा अधिपतिरित्यधिपतिः असि प्राणायेति प्राणाय त्वा प्राणमिति प्राणं जिन्वा यन्ता असि अपानायेत्यपानाय त्वा अपानमित्यपानं जिन्वा सगं सर्प इति संसर्पः असि चक्षुषे त्वा चक्षुः जिन्वा वयोधा इति वयः धाः असि श्रोत्राय त्वा श्रोत्रं जिन्वा त्रिवृदिति त्रिवृत् असि प्रवृदिति प्रवृत् असि संवृदिति संवृत् असि विवृदिति विवृत् असि सगं रोह इति संरोहः असि नीरोह इति निरोहः असि प्ररोह इति प्रारोहः असि अनुरोह इत्यनुरोहः असि वसुकः असि वेषश्रिरिति वेषश्रिः असि वस्यष्टिः असि राज्ञी असि प्राची दिक् वसवः ते देवाः अधिपतय इत्यधिपतयः अग्निः हेतीनां प्रतिधर्तेति प्रतिधर्ता त्रिवृदिति त्रिवृत् त्वा स्तोमः पृथिव्यां श्रयतु आज्यम् उक्थम् अव्यथयत् स्तब्धातु रथन्तरमिति रथं तरं सामा प्रतिष्ठित्या इति प्रतिष्ठित्यै विराडिति विराट् असि दक्षिणादिक् रुद्राः ते देवाः अधिपतय इत्यधिपतयः इन्द्रः हेतीनां प्रतिधर्तेति प्रतिधर्ता पञ्चदश इति पञ्चादशः त्वा स्तोमः पृथिव्यां श्रयतो प्रउगम् उक्थम् अव्यथयत् स्तब्धातो बृहत् साम प्रतिष्ठित्या इति प्रतिष्ठित्यै सम्राडिति सम्राट् असि प्रतीचि दिक् आदित्याः ते देवाः अधिपतय इत्यधिपतयः सोमः हेतीनां प्रतिधर्तेति प्रतिधर्ता सप्तदश इति सप्तादशः त्वा स्तोमः पृथिव्यां श्रियतो मरुत्वतीयम् उक्थम् अव्यथयत् स्तब्धातो
సంజ్ఞానం విజ్ఞానం ప్రజ్ఞానం జానదభిజానత్ సంకల్పమానం ప్రకల్పమానముపకల్పమానముపక్తం క్లుప్తం శ్రేయో వసీయ ఆయత్ సంభూతం భూతం చిత్రః కేతుః ప్రభానాభాన్ సంభాన్ జ్యోతిష్మాగస్తేజస్వానాతపగ్స్తపన్నభితపన్ రోచనో రోచమానః శోభనః శోభమానః కళ్యాణః. అవధరించగదయ్య అన్ని రసములు నీవు దివురుచున వెనిజే తేనెమో విరసము. అవధరించగదయ్య అన్ని రసములు నీవు దివురుచున వెనిజే తేనెమో విరసము. చక్కదనాన శృంగార రసము వెలయ బొమజంకెనల వీర రసము. చెలియ చక్కదనాన శృంగార రసము వెలయ బొమజంకెనల వీర రసము. కలయురతి కాంక్షలను కరుణారసము. కలయు రతి కాంక్షలను కరుణారసము. అలరుమై పులకలను అద్భుత రసం. అవధరించగదయ్య అన్ని రసములు నీవు దివురుచున వెనిజే
मेनका च सहजन्येति सहजन्या च अप्सरसौ दंक्ष्णवः पशवः हेतिः पौरुषेयः वधः प्रहेतिरिति प्रहेतिः अयं पश्चात् विश्वव्यच इति विश्वव्यचः तस्य रथप्रोत इति रथप्रोतः च असमरथ इत्यसमरथः च सेनानिग्रामण्यापिति सेनानि ग्रामण्यौ प्रम्लोचन्तीति प्रम्लोचन्ति च अनुम्लोचन्तीत्यनुम्लोचन्ति च सरसौ सर्पाः हेतिः व्याघ्राः प्रहेतिरिति प्रहेतिः अयम् उत्तरादित्युत्तरात् संयद्वसुरिति संयत् वसुः तस्य सेनजिदिति सेनाजित् च सुषेण इति सुसेनः च सेनानिग्रामण्यापिति सेनानि ग्रामण्यौ विश्वाची च घृताची च अप्सरसौ सर्पा आपः हेतिः वातः प्रहेतिरिति प्रहेतिः अयम् उपरि अर्वाग्वसुरित्यर्वाक् वसुः तस्य तार्क्ष्यः च अरिष्टनेमिरित्यरिष्टनेमिः च सेनानिग्रामण्यापिति सेनानि ग्रामण्यौ उर्वशी च पूर्वचित्तिरिति पूर्वचित्तिः च अप्सरसौ विद्युदिति विद्युत् हेतिः अवस्फूर्जन्नित्यवस्फूर्जन् प्रहेतिरिति प्रहेतिः तेभ्यः नमः ते नः मृडयन्तु ते यं विश्व ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा